श्रीनारायणे स्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैशाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधि दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबगलामुखी स्तोत्रम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभु। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदां स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरवोवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोकी विजयी भवेत्। ओम अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लं बीजम् ऐं कीलकं पुरुषार्थ चतुष्टये जपे विनियोगः। शिरो मे बगला पातु
हृदयेकाक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगला मुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे। पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणाद्दस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखे। पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वस्ये चाकर्षणे चैव मारणे मोहने तथा। महाभये विपत्तौ च पठेत्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल। लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक। नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण। ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत। जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छन। मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः। त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं। त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिपापहर्ता। विज्ञापितं ते ददशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीनारायण स्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं। विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः। वेदैशाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो। यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव। गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते। वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं
हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतं कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुः सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबगलामुखी स्तोत्रम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभु वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदां स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरवोवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोकी विजयी भवेत्। ओम अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लं बीजम् ऐं कीलकं पुरुषार्थ चतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदये काक्षरी परा ओम ह्रीं ओम मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरी जिह्वान्धरा पातु कंठं मे बगला मुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी श्रीविद्यासमयो पातु मातंगी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणाद्दस्य पूजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखी
पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वस्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेत्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिपापहर्ता विज्ञापितं ते ददशेष साक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीनारायण स्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैशाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतं। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं
श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुः सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबगलामुखी स्तोत्रम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभु वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदां स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरवुवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोकी विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लं बीजम् ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरी जिह्वान्धरा पातु कंठं मे बगला मुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मन्मुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणाद्दस्य पूजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखी पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वस्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेत्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीलक्ष्मीनारायण स्तोत्रम् श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्
त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिपापहर्ता विज्ञापितं ते ददशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीनारायणे स्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैशाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबगलामुखी स्तोत्रम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभु। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदां स्मरणात् पुण्यं
त्राहि मां दुःखनाशनम्। श्रीभैरवुवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोकी विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्री बगलामुखी देवता लं बीजम् ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरी जिह्वान्धरा पातु कण्ठं मे बगला मुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे। पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणाद्दस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखी। पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वस्ये चाकर्षणे चैव मारणे मोहने तथा। महाभये विपत्तौ च पठेत्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल। लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक। नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण। ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत। जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छन। मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः। त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं। त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिपापहर्ता। विज्ञापितं ते ददशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीनारायण स्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं। विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं। वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः। वेदैशाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो।
यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननं एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीबगलामुखी स्तोत्रम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभु। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदां स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरवोवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोकी विजयी भवेत्। ओम अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्री बगलामुखी देवता लं बीजम् ऐं कीलकं पुरुषार्थ चतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ओम ह्रीं ओम मे ललाटे च बगला वैरिनाशिनी। गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरी जिह्वान्धरा पातु कंठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु
मातङ्गी दुरिता शिवा पातुपुत्रां सुतां चैव कलत्रां कालिका मम पातु नित्यां भ्रातरं मे पितरां शूलिनी सदा सन्देहि बगला देव्याः कवचं मन्मुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणाद्दस्य पूजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखे पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वस्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेत्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः तत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिपापहर्ता विज्ञापितं ते ददशेष साक्षिन् मामुद्धरार्तं पतितं तवाग्रे। श्रीनारायण स्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैशाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतं
कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दुवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुः सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीबगलामुखी स्तोत्रम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभु वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदां स्मरणात् पुण्यं त्राहि मां दुःखनाशनं श्रीभैरवुवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोकी विजयी भवेत् ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लं बीजम् ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदये काक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरी जिह्वान्धरा पातु कंठं मे बगला मुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मन्मुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणाद्दस्य पूजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखी पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वस्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेत्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीलक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्।
दामोदरमहोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथाभिपापहर्ता विज्ञापितं ते ददशेष साक्षिन् मामुद्धरार्तं पतितं तवाग्रे।